राम राम राम। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तन्नमामि गजाननम्। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। राम राम राम. Swagatam to all of you for the 23rd class of chanting Vishnu Sahasranama Stotram. My sincere salutations to all the elderly scholars, elderly people who are in this journey with us, and dhanyawadaha, sincere thanks to all of you for joining the class today. As I said, today is the 23rd class. What we will do is we have learnt up to 73rd shloka starting from in the Sahasranama apart from the Dhyana shloka. So just for the benefit of everyone, we will still continue to chant 1 to 73. We'll have as usual few Dhyana shlokas and 1 to 73, maybe little faster, and then we'll start learning from the 74th shloka. The idea is also behind chanting all the 73 shloka is that all of you chant together, and by the time in maybe in next 10-15 classes, by the time we finish the class, everyone start memorizing these shlokas. That's the whole purpose. So chant loudly even though you are on mute. That's the whole purpose. With that we will start. Just give me one. ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय
शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये. With that, I will take the help of the panelists who are there to chant all the 74 slokas, and then I will come back for the new sloka. Urmi, can you chant the first 20 slokas from Vishwam till the 20 slokas? Yes, sir. विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिषुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः
महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महाधृदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः। मरीचिर्धमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः सग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। इषु किञ्चित् शीघ्रं वदामः। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धितः सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः। अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमितासनः
उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भुः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञइज्ञो महेज्ञश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधः वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मकृद्धर्मी सदसच्चरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिस्तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः वेधात्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासः वाचस्पतिरजो निजः त्रिसामासामगः साम निर्बाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तः निष्ठा शान्तिः पराजणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवत्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः सङ्गश्यतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषजो भूषणो भूतिः विशोकः शोकनाशनः
अर्च्यष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपादः कामीकान्तः कृतागमः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामजः मनोजवस्तीर्थकरः वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमनाहविः। धन्यवादः। ऊर्मि। सद्गतिः सत्कृतिः सत्ता सद्गतिः सत्कृतिः सत्ता सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सद्भूतिः सत्परायणः सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः शूरसेनो यदुश्रेष्ठः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः सन्निवासः सुयामुनः सन्निवासः सुयामुनः। In this shloka there are many visargas which are joined with the sakara, hence everywhere you have to add additional sakara. Sadgatihi satkritihi sadgatis satkritihi, again satkritihi satta satkratis satta. That's in the first pada. In the second pada, sadbhutihi, bha is mahaprana, sadbhutihi satparayanaha sadbhutis satparayanaha. That's in the second pada. In the third pada, shuraseno yadushreshthah, tha is mahaprana. I have not highlighted, I'll highlight later. Tha is mahaprana. Then sannivasaha suyamunaha sannivasas suyamunaha. Please note all these while chanting this shloka. Sadgatis satkritis satta sadbhutis satparayanaha. सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। issue. भूतावासो वासुदेवः भूतावासो वासुदेवः भूतावासो वासुदेवः सर्वासुनिलयो नलः सर्वासुनिलयो नलः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तः
दर्पः दर्पदो दृप्तः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः दुर्धरोधा पराजितः दुर्धरोधा पराजितः two Mahapranas in this shloka. Durdhara, dha is Mahaprana, atha parajitah, tha is Mahaprana. Durdharotha parajitah. Otherwise, comparatively compared to previous shloka, easier shloka in terms of the pronunciation. Bhuta vaso vasudevah sarva sunilayo nalaha. भूतावासो वासुदेवः सर्वासु निलयो नलः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः रश्मि विश्वमूर्तिर्महामूर्तिः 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 दीप्तमूर्तिरमूर्तिमान् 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 अनेकमूर्तिरव्यक्तः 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 शतमूर्तिः शताननः शतमूर्तिः शताननः शतमूर्तिः शताननः in this shloka to note is in the second line, fourth pada, shatamurtihi shatananah, shatamurtish shatananah. Otherwise it is fairly split. Vishwamurtir mahamurtihi diptamurtiramurtiman. विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः धन्यवादः ऊर्मि एको नैकः स वः कः किम् एको नैकः स वः
सवः कः किम् एको नैकः सवः कः किम् यत्तत् पदमनुत्तमम् यत्तत्पदमनुत्तमम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः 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 माधवो भक्तवत्सलः माधवो भक्तवत्सलः माधवो भक्तवत्सलः in this shloka eko naikah savah naikah savah savah kah savah kah kim these are the things. So all the things eko naikah savah kah kim, that's how it is to be pronounced. In the second line lokabandhuhu dha is mahaprana, lokanathaha dha is mahaprana, madhavaha dha is mahaprana, bhaktavatsalaha bha is mahaprana. Note all these while chanting this shloka. एको नैकः सवः कः किम् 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 यत्तत् पदमनुत्तमम् एको नैकः सवः कः किम् यत्तत्पदमनुत्तमम् एको नैकः सवः कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः लोकबन्धुलोकनाथः माधवो भक्तवत्सलः लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः While you said while you were chanting the first time, there was, I couldn't hear the rakara there. Lokabandhuhu lokanataha lokabandhur lokanataha. Second time you corrected, which is good. So all others also please note it is lokabandhur lokanathaha. So there is rakara there. एको नैकः सवः कः किम् यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः एको नैकः सवः कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः एको नैकः सवः कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः issue सुवर्णवर्णो हेमाङ्गः सुवर्णवर्णो हेमाङ्गः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी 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 वीरः विषमः शून्यः वीरः विषमः शून्यः वीरः विषमः शून्यः घृताशीरचलश्चलः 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 in this shloka first line is almost straightforward. In the second line viraha vishamaha shunyah, you have to differentiate between sha and sha, and then vishama shunyah, it becomes vishama shunyah. And in the fourth pada ghra ghr is gha is mahaprana, ghrita ghrita shirah chalaschalah. So first time you have to say cha, and in the second time it is cha, chalaschalah. We have to note that while chanting the shloka. सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी.
सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः वीरः विषमः शून्यः घृताशीरचलश्चलः वीरः विषमः शून्यः घृताशीरचलश्चलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः उत्तमम् रश्मि अमानीमानदो मान्यः अमानीमानदो मान्यः अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् लोकस्वामी त्रिलोकधृक् लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सुमेधा मेधजो धन्यः सुमेधा मेधजो धन्यः सत्यमेधाधराधरः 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 let us to note in this shloka in the first line Lokaswami Trilokadhrik dha is Mahaprana dhrik. You might also note that in some text it is also written as Trilokadhrit. Both are correct. If you tell Trilokadhrik, that is also correct. If you say Trilokadhrit, that is also correct. So there is Pathabeda. But both has the same meaning. One who is wearing the entire three words Trilokadhrik, Trilokam Dhareti. Trilokadhrik. So either you can say Trilokadhrik or Trilokadhrit. In the second line, Sumedha, Dha is Mahaprana, Medhajo, Dha is Mahaprana, Dhanyaha, Dha is Mahaprana again, Satyamedha, Dha is Mahaprana, Dharadhara, again there are two Mahapranas there. Note all these while chanting this shloka. Amanimanado manyaha lokaswami trilokadhrik. अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः सुमेधा मेधजो धन्यः सत्यमेधाधराधरः सुमेधा मेधजो धन्यः सत्यमेधाधराधरः अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः
Urmi. तेजो वृषोद्युतिधरः तेजो वृषो द्युतिधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः सर्वशस्त्रभृतां वरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः प्रग्रहो निग्रहो व्यग्रः प्रग्रहो निग्रहो प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः नैकशृङ्गो गदाग्रजः नैकशृङ्गो गदाग्रजः Let us to note in this shloka, Tejo Vrusho Dyutidharaha, Dha is Mahaprana, Sarva Shastra Bhritam Varaha, Bha is Mahaprana, Bhritam Varaha, Anuswara followed by Vakara, Bhritam Varaha. These are the letters that you need to note in this shloka. Tejo Vrusho Dyutidharaha, Sarva Shastra Bhritam Varaha. तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः इषु चतुर्मूर्तिश्चतुर्बाहुः इषु रश्मि चतुर्मूर्तिश्चतुर्बाहुः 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 चतुर्व्यूहश्चतुर्गतिः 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 चतुरात्मा चतुर्भावः चतुरात्मा चतुर्भावः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् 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 Let us to note in this shloka is, even though I have not highlighted, Chaturmurtihi Chaturbahuhu. Therefore, Rakara should come there. Chaturmurtir Chaturbahuhu. Chaturbahuhu. Again, Chaturvyuhaha Chaturgatihi. Chaturatma Chaturbhavaha. Bha is Mahaprana. Chaturbhavaha. Chaturveda Videkapat. Everywhere, Rakara should be pronounced correctly. चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः
चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् उत्तमम्. Ishu, have you come back? Maybe no. Urmi. Samavarto nivrittatma समावर्तो निवृत्तात्मा समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्जयो दुरतिक्रमः दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुर्लभो दुर्गमो दुर्गः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिह दुरावासो दुरारिह दुरावासो दुरारिह. Let us to note in this shloka Samavarto Nivrittatma Durjayah Durtikramah Durlabha. Bha is Mahaprana. Otherwise it is there are no other Mahapranas or Visarga which are joining. Note Durlabha. Samavarto Nivrittatma Durjayo Duratikramaha. समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिह दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिह दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिह. समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिह समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिह समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिह. रश्मि शुभांगो लोकसारंगः शुभांगो लोकसारंगः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः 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 इन्द्रकर्मा महाकर्मा इन्द्रकर्मा महाकर्मा इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः कृतकर्मा कृतागमः कृतकर्मा कृतागमः. Let us to note in the shloka Shubhangah. Bha is Mahaprana.
Tantuvardhanah. Dha is Mahaprana. Please note these two. Shubhango lokasarangah sutantustantuvardhanah. शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः Indrakarma Mahakarma Kritakarma Kritagamah. इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः Shubhango lokasarangah sutantustantuvardhanah. Indrakarma Mahakarma Kritakarma Kritagamah. शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः Uttamam. Amogha. Now we will chant all the shlokas that we have learnt today. All the new shlokas we will chant together. Sadgatis Satkritis Satta Sadbhutis Satparayanah Shuraseno Yadushreshthah Sannivasas Suyamunah. सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः. क्षम्यताम्. भूतावासो वासुदेवः सर्वासुनिलयो नलः. दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः. भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः. विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः स वः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः. एको नैकः स वः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः. सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः. अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधदो धन्यः सत्यमेधाधराधरः
तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उत्तमं धन्यवादः. With that we will go back to whoever wants to practice now. You can start raising your hands. We will try chanting all the 10 shlokas. We still have 5 more minutes, 3 minutes actually, but we'll maybe take 2-3 minutes more so we can get chance for some people from here. 75th shloka. Whoever is raising your, whoever wants to practice can raise your hands. I'll come now one by one. Shailaja ji, Sadgati Satkrithi. सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः. Uttamam, Uttamam. Very good. Thank We have you. one more. Dhanyawada. One more. Shamitam, say. One more participant is here. Sure. Next shloka. Bhuta Vaso. Namaskaram. Namaskara. Bhuta Vaso Vasudevah. भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः. Uttamam, Uttamam. Dhanyawada. Chitra Tyagarajan. Vishwamurtir Mahamurtihi. Self-muted. I have unmuted myself, Mahodaya. Namaste, Mahodaya. Namaste. Vishwamurtir Mahamurtihi. विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः. Uttamam, Uttamam. Dhanyawada. Mahalakshmi Balaji. Eko Naikah. You are self-muted. Eko Naikah. नमस्ते महोदय. Namaste. Eko Naikah. एको नैकः किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः. Uttamam, Uttamam. Dhanyawada. धन्यवादः. Yes, Bhavani. Yes, Bhavani. Namaste. Namaste. Suvarnavarno Hemangah. Suvarnavarno Hemangah Varangastandanaangatihi gati Viraha Vishamashunyaha
घृताशीरच्छलश्चलः Can you chant once again? Same shloka. सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनागती वीरः विषमः शून्यः घृताशीरच्छलश्चलः Uttamam, uttamam. Dhanyavadah. Pramod KM. Amani. Pramod KM. Yourself muted. Amani. नमो नमः Namo नमो नमः Namah. महोदय अमानी मानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः Uttamam, uttamam. Dhanyavadah. धन्यवादः Uma K. Tejo Vrusho. Uma K. Tejo Vrusho. Uma, we are not able to hear you. You hear me now? Yes, I can hear you now. Tejo Vrusho. तेजो वृषो द्युतिधरः सर्वशस्त्रप्रथाम्बरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाप्रजः. Very good. Small input. Bhritam Varaha. Bhritam Varaha, you said, which is also right. Bhritam Varaha, that is one thing. The other thing is also in the second line, Naika Shrungo Gadagraja. There are many people who say it as Naika Shrungo Gadagraja, but it is Naika Shrungo Gadagraja. There is no additional shakara there. Naika Shrungo Gadagraja. That's all. I've heard many people saying Naika Shrungo Gadagraja. Can you chant once again? अस्तु जी. तेजो वृषो द्युतिधरः सर्वशस्त्रप्रथाम्बरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाप्रजः. उत्तमं. धन्यवादः. धन्यवादः. भाग्य चतुर्मूर्तिश्चतुर्बाहुः. Bhagya, we are not able to hear you. Chaturmurtis Chaturbahu. Guess we can't hear. Okay. Rasika Chaturmurtihi. चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात्. उत्तमं, उत्तमं. धन्यवादः. रेवा समावर्तो Reva, we are not able to hear you. Samavarto Nivrittatma. Okay. Archana Varma. Samavarto Nivrittatma. Nivrittatma Durjayo Duratikramaha Durlabho Durgamo Durgaha Duravaso Durariha. Uttamam, uttamam. Dhanyavadah. Arti Shubhango. Shubhango Lokasharanga Sutantustantu Vardhanaha Indrakarma Mahakarma Kritakarma Kritagamaha. Uttamam. Small input. Loka Sarangaha. I heard it as Loka Sharanga. Just correct it as Sa. It is Sakar. Sarangaha. Visarga is there. Shubhango Loka Saranga. Shubhango Lokasaranga Sutantustantu Sarangaha. Loka Sarangaha. Shubhango Lokasarangah Sutantustantu Vardhanaha
इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उत्तमं, धन्यवादः। अतुल पांडे। हेलो, प्रणाम महोदय। Pranamah. Okay, I know that we are late, 8:35, 5 minutes out. Since there are many other people also, maybe we'll do it one more round. But people who are on hard pressed time, please feel free to leave, no problem. But if you want to chant, we will do maybe, we'll take maybe 5 more minutes and then I end the class. So go to 75th shloka. Atul Pandey, Sadgatihi, Sadgatihi. Okay, sir. Sir, the slide. Yeah, yes. Sadgati, Satkriti, Satta, Sadbhuti, Satparayanah, Surasheno Yadu Shrestah, Sannivasa Suyamunah. Very good, Uttamam. The small input is when the visarga is followed by sakara, there is additional sakara comes. Sadgatis, Satkritis, Satta. So you have to stress on that sakara there. If you can chant once again. Sadgati, Satkriti, Satta, Sadbhuti, Don't split there. Satparayanah. 1 minute. Don't split. Sadgati, Satkriti, Satta. Don't split. Don't give a pause in between. Sadgatis, Satkriti, Satta. Okay, sir. Sadgati, Satkritis, Satta, Sadbhuti, Satyaparayanah, Surasheno Yadushreshta. Kshamyatam. Sadbhutisparayanah. 1 second. Sadbhuti. Bhu is dirgha there. Sadbhutis Satparayanah. Sadbhutisparayanah. Uttamam. Shuraseno. Continue the shloka. Surasheno Yadushreshta Sannivasa Suyamunah. Uttamam. Keep practicing. Dhanyavadah. Bamini Rajagopalan. Bhutavaso. राम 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 सर। राम। भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तः दुर्धरोऽथा पराजितः। उत्तमं धन्यवादः। चंचल वाद्वा विश्वमूर्तिर्महामूर्तिः। चंचल वाद्वा विश्वमूर्तिर्महामूर्तिः। राम विश्वमूर्तिर्महामूर्तिः दीपमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिशताननः। उत्तमं राम धन्यवादः। राम। हरिणी भरत एको नैकः। हरिणी भरत, यू आर सेल्फ म्यूटेड। नमस्ते महोदय। नमस्ते। एको नैकः। एको नैकस्तवः किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः। उत्तमं धन्यवादः। जयकुमार दुरैराजु सुवर्णवर्णो। जयकुमार, यू आर सेल्फ म्यूटेड। नमस्कारः। सुवर्णवर्णो हेमांगः। सुवर्णवर्णो हेमांगः वरांगश्चन्दनांगदी वीरः विषमः शून्यः धृताशीलचलश्चलः। उत्तमं धन्यवादः। लीना देश अमानी। लीना देश, यू आर सेल्फ म्यूटेड। अमानीमानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। उत्तमं धन्यवादः। पार्वती नारायण तेजो वृषो। पार्वती नारायण।
नमस्कारं तेजो वृषो द्युतिधरः सर्वशत्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रज. Uttamam. I will teach once. Maybe you can repeat after I teach once. Tejo Vrushodyutidharaha. तेजो वृषो द्युतिधरः Sarvashastrabhritamvaraha. सर्वशस्त्रभृताम्बरः Pragraho nigraho vyagraha. प्रग्रहो निग्रहो व्यग्रः Naikashringo gadagrajaha. नैकशृङ्गो गदाग्रजः. Uttamam. Dhanyavadaha. Revati Biji Chaturmurtihi. Revati, you are self-muted. चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात्. Uttamam, Uttamam. Dhanyavadaha. Next is RK1 band. RKK1. Namaskaram. Namaskara. Shubhango. Oh, Kshamyatam. Samavarto nivrittatma. Samavartho nivrittatma durjayo duratikramaha durlabho durgamo durgaha duravaso durariha. Uttamam. Dhanyavadaha. Sarayu Kannan. Shubhangaha. शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः. Uttamam. Dhanyavadaha. VN Meena. Same shloka. Shubhango Lokasaranga. Namaste. Shubhango Lokasaranga. शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः. Uttamam. Dhanyavadaha. Dhanyavadaha. With that, we will stop our we'll end our today's class. Kshamyatam for taking 15 minutes more time for the practice of, there are many people who wanted to practice. But as I said, feel free to leave the class when after 8:30 when the teaching is over. As always, please continue your chanting of Vishnu Sahasranama every day. If you're not able to chant, please at least listen to the Vishnu Sahasranama. That itself will remove the kantaka that has come to the world. Please continue your chanting and your prayers. Dhanyavadaha. Lokaha samastaha sukhino bhavantu. Ram Ram Ram. धन्यवादाः.